श्रीगुरुभ्यो नमः हरिः ओम्। अथ ब्रह्मणस्पतिसूक्तम्। ओम् सोमानं स्वर्णं गृणहि ब्रह्मणस्पते कक्षीवन्तय औषिजः यो रेवान्यो अमीवः वसुवित्पुष्टिवर्धनः स नस्य शक्तुजस्तुरः मानशंसो अररुषो धूर्तिः प्रणङ्मर्त्यस्य रक्षाणो ब्रह्मणस्पते सघा वीरो नरिष्यति जमिन्द्रो ब्रह्मणस्पतिः सोमो हिनोति मर्त्यम् त्वन्तं ब्रह्मणस्पते सोम इन्द्रश्च मर्त्यम् दक्षिणापात्वं हसः उत्तिष्ठ ब्रह्मणस्पते देवजन्तस्त्वे महे उपप्रजन्तु मरुतः सुदानव इन्द्रप्राशूर्भवासचा त्वामिद्धि सहसस्पुत्रमर्त्य उपब्रूते धने हिते सुवीर्यं मरुत आश्वश्व्यं दधीतजो वाचके प्रैतु ब्रह्मणस्पतिः प्रदेव्येतु सूनृता अच्छा वीरन्नर्यं पङ्क्तिराधसं देवा यज्ञन्न जन्तुनः यो वाघते ददाति सूनरं वसुसधत्ते अक्षितिश्रवाः तस्मा इलां सुवीरामा जजामहे सुप्रतूर्तिमनेहसम् प्रनूनं ब्रह्मणस्पतिर्मन्त्रं वदत्युक्त्यम् यस्मिन्निन्द्रो वरुणो मित्रो अर्यजमा देवा ओकांसि चक्रिरे तमिद्वोचे मा विदथेषु शम्भुवं मन्त्रं देवा अनेहसम् इमां च वाचं प्रतिहर्यथा नरो विश्वे द्वामावो अश्नवत् को देवजन्तमश्नवज्जनं को वृक्तबर्हिषम् प्रप्रदाश्वान् पस्त्याभिरस्थितान्तर्ववत्क्षयन् दधे उपक्षत्रं वृञ्चीतहन्ति राजभिर्भजे चित्सुक्षितिं दधे नास्य वर्तनतरुता महाधनेनार्भे अस्ति वज्रिणः गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत न शृण्वन्नोतिभिः सीदसादनम् न तमं हो न दुरितं कुतश्च न नारातजस्तितिरुर्न द्वजा विनाः विश्वा इदस्माध्वरसो विबाधसेजं सुगोपारक्षसि ब्रह्मणस्पते त्वया वजं सुवृधा ब्रह्मणस्पते स्पार्हा वसुमनुष्या दधीमहि यानो धूरे तलितो जा अरातजोभिसन्ति जम्भजाता अनप्नसाः अनानुतो वृषभो जग्मिराहवन्निष्टत्ता शत्रुं मृतनासुसासहिः हसि सत्यरुणजा ब्रह्मणस्पत उग्रस्य चिद्दमिता वीळुहर्षिणः
विश्वेभ्यो हित्वा भुवनेभ्यस्परित्वष्टा जनत्साम्नः कविः सरुणचिदृणजा ब्रह्मणस्पतिर्द्रुहो हन्ता महऋतस्य धर्तरी ब्रह्मणस्पते त्वमस्य जन्ता सूक्तस्य बोधितनजं च जिन्वा विश्वं तद्भद्रं यदवन्ति देवा बृहद्वदेम विदथे सुवीराः योनन्त्वान्यनमन्योजसोतादर्दर्मन्युनाशम्बराणि वि प्राच्यावयदच्युता ब्रह्मणस्पतिराचा विशद्वसुमन्तं विपर्वतम् तद्देवानां देवतमाजकर्त्वमश्रत्नं दृढ़ा व्रदन्तवीलिता उद्गा आजदभिनद्ब्रह्मणावलमगोहत्तमो व्यचक्षजत्स्वाहा अस्मास्यमवतं ब्रह्मणस्पतिर्मधुधारमभिजमोजसा तृणत् तमेव विश्वे पपिरे स्वर्दृशो बहुसाकं सिसिचुरुत्समुद्रिणम् सनाता काचिद्भुवना भवी त्वामाद्भिः शरद्भिर्दुरो वरन्तवः अजतन्ता शरतो अन्यदन्यदिद्या चकारवजुना ब्रह्मणस्पतिः अभिनक्षन्तो अभिजेतमानशुर्निधिं पणीनां परमं गुहाहितम् ते विद्वांसः प्रतिचक्ष्यानृता पुनर्जत उवायन्तदुदीजुराविशम् ऋता वा नः प्रतिचक्ष्यानृता पुनरातस्थुः कवजो महस्पथः ते बाहुभ्यान्धमितमग्निमश्मनिनकिश अस्य रणो जहुर्हितम् ऋतज्येन क्षिप्रेण ब्रह्मणस्पतिर्यत्र वष्टिप्रतदश्नोति धन्वना तस्य साध्वीरिषभोजाभिरस्यति नृचक्षसो दृशये कर्णयोनजः ससन्नजः स विनजः पुरोहितः स सुष्टुतः स युधि ब्रह्मणस्पतिः चाक्ष्मो यद्वाजं भरते मतिधनादित्सूर्यस्तपतितप्यतुर्वृथा यो वरे वृजने विश्वथा विभुर्महामुरण्वश्यवसाववक्षिथ स देवो देवान् प्रतिपप्रथे पृथुविश्वे धुता परिभूर्ब्रह्मणस्पतिः विश्वं सत्यं मघवानायुवोरिदापश्चन प्रमिनन्ति व्रतं वा अच्छेन्द्रा ब्रह्मणस्पति हविर्नो नञ्युजेव वाजिना जिगातम् उताशिष्ठा अनुशृण्वन्ति वह्नजः सभेजो विप्रो भरते मतीधना वीळुद्वेषा अनुवश ऋणमादधिः सह वादी समिते ब्रह्मणस्पतिः ब्रह्मणस्पतेरभवद्यथा वशं सत्यो मन्युर्महि कर्मा करिष्यतः योगा उता जत्स दिवे विचा भजन्महीवरीतिः शवसा सरत्पृथक् ब्रह्मणस्पते सुजमस्य विश्वः राजस्यामरथ्यो वयस्वतः वीरेषु वीराङ्गुपबृङ्घिनस्त्वं यदीशा नो ब्रह्मणावेशि मेहवम् इन्धानो अग्निं वनवद्वनुष्यतः कृतब्रह्मा शूशुवद्रातः व्यहित
जातेन जातमति सप्रसरसृते यञ्युजं गृणते ब्रह्मणस्पतिः वीरेभिर्वीरान्वनवद्वनुष्यतो गोभीरजिं पप्रथद्बोधतित्मना तोकं च तस्य तनयं च वर्धते यञ्युजं गृणते ब्रह्मणस्पतिः सिन्धुर्नक्षोदशिमी वाङ्घ्रघाजतो वृषे वध्रीङ्रभिवष्ट्योजसा अग्नेरिव प्रसितिर्नाहवर्तवे यञ्युजं गृणते ब्रह्मणस्पतिः तस्मा अर्षन्ति दिव्या असश्च तस्य सत्त्वभिः प्रथमो गोषु गच्छति अनिभृष्टतविशिर्हन्त्योजसा यञ्युजं गृणते ब्रह्मणस्पतिः तस्मा इद्विश्वे धुनजन्तसिन्धवोच्छिद्रा शर्मदधिरे पुरुणी देवानां सुम्ने सुभगः स एधते यञ्युजं गृणते ब्रह्मणस्पतिः ऋतुरिच्छं सो वनवद्वनुष्यतो देवजन्निदते वजन्तमभ्यसत् सुप्रावीरिद्वनवत्पृत्सु दुष्टरं यज्वेद यज्ञोर्विभजाति भोजनम् यजस्ववीरप्रविहिमनाजतो भद्रं मनः कृणश्व वृत्रतूर्ये हविष्कृणश्व सुभगो यथा ससि ब्रह्मणस्पतेरव आवृणीमहे स इज्जनेन स विशा स जन्मना स पुत्रैर्वाजं भरते धनानृभिः देवानायः पितरमाविवासति श्रद्धामना हविषा ब्रह्मणस्पतिम् यो अस्मै हव्यैर्घृतवद्भिरविधत्प्रतं प्राचानयति ब्रह्मणस्पतिः वृष्यति मं हसो रक्षति ऋषो ॐ होश्चिदस्मा उरुचक्रिरद्भुतः चत्त इतश्चत्तमुतः सर्वा भ्रूणान्यारुषी रायं ब्रह्मणस्पते तीक्ष्णशृङ्गदृशन्निः अतो यद्दारुप्लवते सिन्धोः पारे अपुरुषं तदारभस्वदुर्हणो तेन गच्छ परस्तरम् अच्छावदातना गिरजरायै ब्रह्मणस्पतिम् अग्निं मित्रन्न दर्शतम् त्वमग्न इन्द्र वृषभः सतामसि त्वं विष्णुरुर्गाजो नमस्याः त्वं ब्रह्मारजि विद्ब्रह्मणस्पते त्वं विधर्तः स च से पुरन्ध्या इन्द्राग्निमित्रावरुणादितिं स्वः पृथिवीन्द्यां मरुतः पर्वताङ्पः उवे विष्णुं भूषणं ब्रह्मणस्पतिं भगन्नु शंसं सवितारमूतये यत्र बाणाः सम्पतन्ति कुमारविशिखा इव तत्रानो ब्रह्मणस्पतिरदितिः शर्म यच्छतु विश्वाः शर्म यच्छतु प्रातरग्निं प्रातरिन्द्रं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं भूषणं ब्रह्मणस्पतिं प्रातः सोममुत रुद्रं हुवेम दधिक्रां वः प्रथममश्विनोशसमग्निं समिद्धं भगमूतये हुवे
इन्द्रं विष्णुं भूषणं ब्रह्मणस्पतिमादित्यां द्यावा पृथिवी अपस्वाहा तमुज्येष्ठं नमसा हविर्भिः सुषेवं ब्रह्मणस्पतिं गृणीषे इन्द्रं श्लोकमहिदैव्यस्य शक्तुजो ब्रह्मणो देवकृतस्य राजा इदं वां ब्रह्मणस्पते सुवृक्तिर्ब्रह्मेन्द्राय वज्रिणे अकारी अविष्टन्धिजोऽधिघृतं पुरन्धीर्जजस्तमर्जो वनुषामरातीः अग्निरुक्थे पुरोहितो ग्रावाणो बर्हिरध्वरे ऋतायामि मरुतो ब्रह्मणस्पतिं देवाङ्गवो वरेण्यं पवित्रं ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वताः अतप्ततनोर्नतदामो अश्नुते श्रुता स इद्वहन्तस्तत्समाशता त्वष्टा माजावेदपसामपस्तमो बिभ्रत्पात्रा देवपाना निशन्तमा शिशीते नूनं परशुं स्वायसंयेन वृश्चादेतशो ब्रह्मणस्पतिः अग्निरिन्द्रो वरुणो मित्रो अर्णजमावजुः पूषा सरस्वती सजोषसः आदित्या विष्णुर्मरुतस्वर्बृहत् सोमो रुद्र अदितिर्ब्रह्मणस्पतिः स ईं सत्येभिः सखिभिः शुचद्भिर्गोधाय संविधनसैरदर्दः ब्रह्मणस्पतिर्वृषभिर्वराहैर्घर्मस्वेदेभिर्द्रविणं व्यानट् ब्रह्मणस्पतिरेता सङ्कर्मार इवाधमत् देवानां पूर्व्ये युगे सतः सदजायत यदिन्द्रब्रह्मणस्पतेभिद्रोहञ्चरामसि प्रचेतान आङ्गिरसो द्विषतां पात्वं हसः इममिन्द्रो अदिधरध्रुवं ध्रुवेण हविषा तस्मै सोमो अधिब्रवत्तस्मा उब्रह्मणस्पतिः अभिवर्तेन हविषा जेनेन्द्रो अभिवावृते तेनास्मान् ब्रह्मणस्पतेभिराष्ट्राय वर्तजा अग्निर्जेन विराजति सूर्यो येन विराजति विराज्येन विराजति तेनास्मान् ब्रह्मणस्पते विराजसमिधं कुरु ॐ शान्तिः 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 हरिः ॐ।